ब्रह्मनिधये वासिष्ठाय नमो नमः। పట్టుకోండి। కూజంతం రామ రామేతి మధురం మధురాక్షరం నిధయే సర్వవిద్యానాం దక్షిణామూర్తయే నమః। వసుదేవసుతం దేవం కంసచాణూరమర్దనం దేవకీ పరమానందం కృష్ణం వందే జగద్గురు। జ్ఞానానందమయం దేవం నిర్మలం స్ఫటికాకృతిం ఆధారం ఆధారం సర్వవిద్యాంతకం। సమర్పయామి పుష్పాలు। తెచ్చిస్తారు. ఇవన్నీ తెచ్చిమంట. దేవతాభ్యో నమః। శ్రీ లక్ష్మీనారాయణాభ్యో నమః। పుష్పాని పరికల్పయామి। దేవీ ప్రత్యక్షదాయకం తవ ప్రీత్యాధ్యక్ష వక్షా కరన్యాస స ఇత్యాది ప్రకీర్తితః। ధ్యానం వందే పద్మకరాం ప్రసన్నవదనాం సౌభాగ్యదాం భాగ్యదాం హస్తాభ్యాం। एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रो धनदःकालो यमः सोमह्यपाम्पतिः पितरो वसवः हस्तिनो मरुतो मनुः वायुर्वह्निप्रजप्राणरुदकर्तप्रभाकरः आदित्य सवितः सूर्य खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिण्यरेतादिवाकरः हरितस्वसहस्राक्षी सप्त सप्तिमचीमन्तमरीचिमान् तिमिरोन्मदनः शम्भुस्त्वष्टा वार्ताण्डकोन्मान् हिरण्यगर्भासितहस्तपुरो भास्करो रविः। एतत् त्रिवृतं जित्वा युद्धे सुजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधयिष्यसि। एवमुक्त्वा तदागत्य जगाम तथागतम्। एतच्छ्रुत्वा महातेजनश्च शोको भवत्तथा धारयामास सुप्रीता राघव प्रेतात्मवान्। आदित्यं प्रेक्षं जत्वेदं परमं हर्षमवाप्तवान् जनातन्या शुचिर्भूत्वा धनुरादाय नमः शिवाय। वसिष्ठ कुम्भोद्भव गौतमार्य मुनीन्द्र देवार्चित शेखराय चन्द्रार्क वैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय। यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिग मां पाहि मूकाम्बिके। चक्रस्ते चतुरे चराचर जगन्नाथे जगत्पूजिते आर्ताली वरदेवता नता भयकरे वक्षोजभारान्विते विद्ये वेदकलापमौलिगुलुके विद्युल्लता विग्रहे माता पूर्णसुधारसार्द्रहृदये मां पाहि मीनाम्बिके। कोटीराङ्गदरत्नकुण्डलधरे कोदण्डपा मङ्गलं भगवान् विष्णुं मङ्गलं मधुसूदनं नित्याय शुद्धाय च दिगम्बर।